ते बिभर्षयस्तवे शिवां गिरित्रतां कुर्माहिंसे पुरुषं जगत्तु शिवेन च सात्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदे क्षुङ्गं सुमनासत्तु आद्यवोच्यतिथिवक्ता प्रथमो दैव्योऽभिषेक अहङ्गिः सर्वाङ्ग्यं भयः सर्वास्य योदुदान्यः असौ यस्ताम्रो अर्णवदबभ्रुस्सुमङ्गलः ये चेमाङ्गृध्र अभितो दिक्षु श्रिता सहस्रतो वैशाम्यटिहिमिः असव्यो वसर्पति ऊतैनं गोपा अदृशन्नदृशन्नतहार्यः ऊतैनं विश्वा भूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेडुषे अधोये आस्यत्मानोऽहं तेभ्यो कर्म नमः प्रमुञ्च धनुनस्म भयोरार्तनरोज्झयां यास्तते हस्ते शवः पराता भगवोपन्नावतत्यधनुस्वगं सहस्राक्षसते सुधे निशेषिर्यानां मुखा शिवो नः सुमना भव वेद्यं दनकबर्धिनो विसर्यो बाणवाङ्गुता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयस्मान् विश्वतस्मयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानां तदाय दृष्टवे उभाभ्यां मुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् स्वतः अधोयैः स्वारे अस्मिन्नदेहितं महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वर